इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। उपराष्ट्रपतिना जगदीप धनखड़ेन सर्वोच्चन्यायालयद्वारा सद्यः एव विधेयकानां निर्णयस्य समयसीमा निर्धारणविषये प्रदत्तादेशमुद्दिश्य चिन्ता प्रकटिता। त्रयाणां न्यायाधीशानां पीठेन वक्फ वाय यूजर इति धिया वर्गीकृताः सम्पत्तयः सम्प्रति यथावदेव स्थास्यन्तीति उक्तम्। प्रधानमन्त्रिणा नरेन्द्रमोदिना यमुनायाः वर्तमानस्थितेः समाकलनाय समीक्षोपवेशनस्य अध्यक्षता कृता। केन्द्रीयमन्त्री हरदीप सिंह पुरी इत्यनेन नेशनल हेराल्ड प्रकरणे प्रवर्तननिदेशालयस्य आरोपपत्रप्रदानानन्तरं कांग्रेसदलस्य विरोधप्रदर्शनोपरि आक्षेपो विहितः। अपि च आईपीएल क्रिकेट क्रीडा श्रृंखलायाम् अद्य सन्ध्यायां 7:30 आतिथ्यधायिना मुम्बई इंडियन्स इति दलेन सह सनराइजर्स हैदराबाद दलस्य क्रीडा भविता। अथ वार्ताः विस्तरेण। उपराष्ट्रपतिना जगदीप धनखड़ेन सर्वोच्चन्यायालयद्वारा सद्यः एव विधेयकानां निर्णयस्य समयसीमा निर्धारणविषये प्रदत्तादेशमुद्दिश्य चिन्ता प्रकटिता। सः अवदत् यत् भारतेन एतादृशस्य लोकतन्त्रस्य कल्पनापि न कृता यत्र न्यायाधीशाः विधीनां निर्माणं करिष्यन्ति, कार्यकारिणः निर्धारितानि कार्याण्यपि स्वयमेव सम्पादयिष्यन्ति, उच्चसदनत्वेन च कार्यं करिष्यन्ति। अद्य नवदिल्ल्याः उपराष्ट्रपतिनिवासे राज्यसभा प्रशिक्षूणां षष्ठं समूहं सम्बोधयन् श्री धनखड़ः बलं दत्तवान् यत् सत्तायाः प्रयोगं कुर्वन्तः जनाः अत्यन्तं संवेदनशीलाः भवन्त्विति। उपराष्ट्रपतेः इयं टिप्पणी सर्वोच्चन्यायालयस्य सद्यः एव प्रसारितस्य निर्णयस्य उपरि आसीत्, यस्मिन् न्यायालयेन राष्ट्रपतिराज्यपालाभ्यां च विधेयकेषु सहमतिप्रदानाय समयसीमा निर्धारिता आसीत्। केन्द्रप्रशासनेन ह्यः न्यायाधीशानां पीठद्वारा समुत्थापितानां त्रयाणां प्रमुखप्रश्नानां प्रत्युत्तरप्रदानाय इतोप्यधिकसमयस्य अनुरोधानन्तरं सर्वोच्चन्यायालयः अद्य 25,200 वक्फ संशोधनाधिनियमविषयकं वादश्रवणं पुनः करिष्यति। मुख्य न्यायाधीशः संजीव खन्ना, न्यायाधीशः पी.वी. संजयकुमारः, के.वी. विश्वनाथनः इत्येतेषां त्रयाणां न्यायाधीशानां पीठेन सह महाधिवक्ता तुषार मेहता इत्यस्य आश्वासने वक्फ वाय यूजर इति धिया वर्गीकृताः सम्पत्तयः सम्प्रति यथावदेव स्थास्यन्तीति उक्तम्। प्रधानमन्त्रिणा नरेन्द्रमोदिना यमुनायाः वर्तमानस्थितेः समाकलनाय समीक्षोपवेशनस्य अध्यक्षता कृता। उपवेशनेऽस्मिन् गृहमन्त्री अमितशाहः, जलशक्तिमन्त्री सी.आर. पाटिलः, दिल्ल्याः मुख्यमन्त्री रेखा गुप्ता च उपस्थिताः आसन्। केन्द्रीयमन्त्रिणा हरदीप सिंह पुरी इत्यनेन नेशनल हेराल्ड इति प्रकरणे प्रवर्तननिदेशालयस्य आरोपपत्रप्रदानानन्तरं कांग्रेसदलस्य विरोधप्रदर्शनोपरि आक्षेपो विहितः। A nominal amount of कितना 50 लाख रुपया and they acquired the assets for 2,000 crores और आप सेक्शन 8, सेक्शन 25 की बात करते हैं। This is a open and shut case of fraud, corruption and money laundering। मैं आपको याद करवाना चाहता हूं 2014 में जब ये मेट्रोपॉलिटन मैजिस्ट्रेट दिल्ली के सामने केस आया, उस समय मेट्रोपॉलिटन मैजिस्ट्रेट ने कहा था इट अपीयर्स दैट YIL was in fact created as a sham or a cloak to convert public money to personal use। गृहमन्त्रिणा अमितशाहेन केन्द्रीय आरक्षित आरक्षिबलस्य कर्मिणां शौर्यस्य प्रशंसा कृता। उक्तञ्च यत् तेषां वीरता इतिहासे सदा स्थास्यतीति। गृहमन्त्रिणा उक्तं यत् 26,200 मार्च मासान्तं यावत् भारतात् नक्सलवादः समूलं नष्टं यास्यति। अत्र च CRPF इत्यस्य वीरभटाः महत्वपूर्णां भूमिकां निर्वक्ष्यन्ति।
श्री शाहः अद्य मध्यप्रदेशस्य नीमचाख्ये स्थले सीआरपीएफ इत्यस्य 86तमे स्थापनादिवसावसरे आयोजिते समारोहे भाषमाणः आसीत्। तेनोक्तं यत् कोबराख्यायाः वाहिन्याः वीराः राष्ट्रात् नक्सलमोचने अभूतपूर्वं कार्यं कुर्वन्तः सन्ति। तेषाम् अदम्य साहसाधारेणैव राष्ट्रात् नक्सलवादस्य शमन संकल्पना पूर्तिं यास्यति। चाहे कश्मीर की वादियों में आतंकवाद फैलाने वाले, नापाक इरादे रखने वाले आतंकियों के सामने जूझना हो, चाहे पूर्वोत्तर में शांति प्रस्थापित करने के लिए हमेशा तैनात रहना हो, और सबसे बड़ी बात पशुपति टू तिरुपति का एक हौसला रखने वाले दुर्दांत नक्सलियों को आज 4 जिलों में सिमट कर रख देना, ये सारे कारनामों में हमारे सीआरपीएफ के जवानों का बहुत बड़ा योगदान है। अवसरेऽस्मिन् श्री शाहेन वीराः वीरतापुरस्कारेणापि सम्मानिताः। तेन हुतात्मस्थले बलिङ्गतेभ्यः वीरभटेभ्यः श्रद्धाञ्जलिं समर्पयता वीरभटानां पथसञ्चलनस्यापि निरीक्षणं कृतम्। सीआरपीएफ ने देश की एकता और अखंडता बनाए रखने के लिए अपना सर्वोच्च बलिदान देने में कोई कसर नहीं छोड़ी। जब भी देश में कहीं अशांति होती है और गृह मंत्री के नाते जब मुझे मालूम पड़ता है कि सीआरपीएफ का जवान वहां मौजूद है, मैं निश्चिंत होकर अपना बाकी काम करता हूं, क्योंकि मुझे भरोसा है कि सीआरपीएफ है तो विजय सीआरपीएफ के जवान की सुनिश्चित। संस्कृत वार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। 25,200तमवर्षस्य नवीनायकर विधेयकम् आलक्ष्य लोकसभायाः चयन समित्याः नवदिल्ल्यां संसद भवने उपवेशनं प्रचलति। 31 सदस्यानां समित्याः अध्यक्षता भाजपेति दलस्य सांसदः वैजयन्त पाण्डा इत्येषः कुर्वन् अस्ति। समितिः संसदः प्राविट सत्रस्य प्रथमे दिवसे स्वप्रतिवेदनं प्रस्तोष्यति। भारतीय जनता पार्टी दलेन कांग्रेस नेतुः प्रियंका गान्धीत्यस्याः पतिना रॉबर्ट वाड्रा इत्यमुना सह प्रवर्तन निदेशालयस्य अन्वेषणमभिलक्ष्य उक्तं यत् भ्रष्टाचारिणः विरुध्य अयं महान् युद्धोऽस्तीति। नवदिल्ल्यां वार्ताहरैः सह भाषमाणेन दलप्रवक्त्रा गौरव भाटिया इत्यनेन आरोपितः यत् वाड्रा इत्यनेन बृहन्मात्रायां भ्रष्टाचारो विहितः। सश्च गत कांग्रेस प्रशासनेन संरक्षितः आसीत्। तेनोक्तं यत् अस्मिन् भूमिक्रय विक्रय प्रकरणे 4 मासेष्वेव तेन 70% यावत् लाभः समर्जितः। संयुक्त राष्ट्र व्यापार विकास संघटनम् इत्यस्य सद्यः प्रकाशित प्रतिवेदनानुसारं भारतं वर्षेऽस्मिन् 6.5% वृद्ध्या सह सर्वातिद्रुततया वर्धमाना प्रमुखा अर्थव्यवस्थेति स्थास्यति। अपरत्र भारतेतरा अर्थव्यवस्था अधोगतिशीला सन्दृश्यते। केन्द्रीय जलशक्ति मंत्री सीआर पाटिलः एकम् आभासीय पटलं समुद्घाटितवान्। अद्य नवदिल्ल्यां पेयजलस्य जैव विविधतायाः संरक्षणमुद्दिश्य मन्त्री राष्ट्रिय स्वच्छ गंगा अभियानस्य तत्त्वावधाने भारतीय वन्यजीव संस्थानस्य विभिन्न परियोजनानां समीक्षोपवेशनञ्च अकरोत्। भारतस्य अद्यतन जंगम दूरवाणी इत्यस्याः निर्यातः विगत वित्तवर्षे 2 लाख कोटि रूप्यकाणां कीर्तिमत् स्तरं प्राप्तवान्। गत वित्तीय वर्षस्य प्रथम 10 मासेषु भारतस्य बृहत्तम निर्यातरूपेण जंगम दूरवाणी समुद्भूता अस्ति। भारतीय ऋतुविज्ञान विभागेन पूर्वानुमानं कृतमस्ति यत् हिमाचल प्रदेशे इतोपि दिनद्वयं यावत् ऋतोः असमीचीनता स्थास्यतीति। विभागेन काषायी संचेतना प्रकाशितास्ति यत् विशेषतः 18-19 दिनाङ्कयोः शिमलायाम् अत्युत्कटवर्षां भविष्यतीति। अन्ते क्रीडावार्तासु आईपीएल क्रिकेट क्रीडा श्रृंखलायाम् अद्य सन्ध्यायां 7:30 आतिथ्यधायिना मुम्बई इंडियन्स इति दलेन सह सनराइजर्स हैदराबाद इति दलस्य क्रीडा भविता। ह्यः क्रीडितायां क्रीडायाम् अतिरोमाञ्चकरीं स्थितिं यावत् संघर्षोऽयं सम्प्राप्तः, यत्र दिल्ली राजस्थानयोर्दले समानाङ्क धृत्वा सुपर ओवर इति विशिष्ट कन्दुकक्षेपणचक्रं प्रविष्टे। अन्ते च दिल्ली कैपिटल्स इति दलेन जयो लब्धः। इति वार्ताः।